मन्नितामर शिरस्तट रत्न दीप्ति तोया विभासि चरणा भुजयुग्ममीशम् अर्हन्ते मुन्नत पदे पदे माभिनमे तन्मूर्ति शोधभिषेक विधिं करेसि। अथ पौराणिक देववंदनायां पूर्वाचार्य कमल भाव पूजा बंदस्तव समेतम श्री पंच महागुरु भक्त कायस्वर्गम कुर्वयम। नो बार नमोकार। चेहरा ऐसा रख। पीले वाले चावल पुष्प ले लें आप लोग, सभी लोग जो खड़े हैं। या कृतिमा स्थितारा प्रतिमा जिनस्य संस्नापयन्ति पुरभूत मुखादयष्टा सद्भाव लब्धि समय आदि निमित्त योगा तत्वैव मुज्जल धिया कुसुमं क्षिपामि दिव्य पुष्पांजलि क्षिपामि। श्रीपीठ क्लप्ते विशदाक्षतोदयी श्रीप्रस्तरे पूर्ण शशांक कल्पै श्रीवर्तके चन्द्रमसीति वार्तां सत्यापयन्ते श्रेयां लिखामि। ओम ह्रीं अरहं श्रीकारलेखनं करोमि। पांडुकशिला को हाथ लगाएं। कनकाध्रीनिवं कम्रं पावनं पुण्यकारणं स्थापयामि परम पीठं जनस्नाय भक्तिता। ओम ह्रीं श्री पीठ स्थापनं करोमि। भृंगारी चामर सुदर्पण पीठ कुंभ तालध्वजा तप निवारक भूषिताग्रे वर्धस्य नंद जय पाठ पदाभिलिभि सिंहासने जिन भवन्ते माहं श्रयामि। विश्वादिसुभिरान्तान् जन्मप्तौ जिनचर्चितान् स्थापयाम्यभिषेकाय भक्त्या पीठे महोत्सव। ओम ह्रीं श्री धरतनाथ भगवान पांडुकशिला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। हे भगवान नमोस्तु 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 भगवान। अपने अपने स्थान पे खड़े हो जाएं, जो जहां खड़े हुए थे अपने स्थान पर। हाँ हाँ, चारों कलश रखे हैं, पीछे भी कलश रखे हैं, उन्हें स्पर्श करना है, स्थापना करनी है। श्री तीर्थ कृष्ण परिवर्य विधौ सुरेंद्र क्षीराब्धिवारिभिरपुरय दुग्ध कुंभम ताशां दृशानिव विभावे यथार्णीयान् संस्थापयि कुसुम चंदन भूषिताग्रान् शातकुंभ्य कुंभोदान क्षीराब्धिस्तु पूरितान् स्थापयामि जिनस्नाने चंदनादि सुचर्चितान्। ओम ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। अर्घ लीजिएगा आप लोग, सब लोग एक दूसरे को अर्घ दे दें, जो खड़े पांचों पांचों 10 लोग। हाँ, आनंद निर्भर सुर परमादिगानै वादे त्रिपुर जय शब्द कला प्रशस्तै उद्गीयमान जगति पति कीर्ति में नाम पीठस्थलें वसुविधार चरयोल्लसामि। ओम ह्रीं पीड़िताय जिनाय अर्घम निरपामति स्वाहा। श्रीमान राजनाथ भगवान की जय। चलिए प्रारंभ करते हैं। नहीं बना भाव कोई बात नहीं, पुण्य का युग बनता है तो बहुत भाग्य से ही बनता है, इसलिए हम हाँ जब हम ओम ह्रीं बोले तब कलश करिएगा। कर्म प्रबंधन गणैरपि तप्त गत्वापि भक्ति वशदा परमादिदेव त्वं कल्मष गणोन्मथनाय देव शुद्धोदके रविनयामि महाभिषेकम्। ओम ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं। तं पं बं बं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां ध्रीं ध्रीं द्रावय द्रावय नमोरते भगवते श्रीमते पवित्रतलजनचति स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन प्राप्तान् जनान् सर्वार्थ सिद्धितान्। ओम ह्रीं श्री विश्वादि वीरांतान् जल स्नापमिति स्वाहा। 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 सकल भुवननाथम तब जिनेन्द्रम सुरेन्द्रै रविष्माप्तम स्नातकम स्नाप्य यदुष्वारा विदुना प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ओम ह्रीं श्री विश्वादि वीरांतान् जल स्नापमिति स्वाहा। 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 आप लोग बैठे हैं आठों लोग, अभी बुलाएं। 108 कलश महाशांति धारा करने का सौभाग्य श्रावक श्रेष्ठी पंचाराम जी, श्रीमती शकुंतला, राजीव जी, प्रीति जी, सेजल जी, संभव जी, ललित जी, मनीष जी, संजीव जी, समस्त जैन प्रॉपर्टी पर सकरपुरा दिल्ली के लिए बहुत बहुत मंगलमय शुभकामना। और शाह बजाज परिवार श्रावक श्रेष्ठी श्रीमान रविंद्र जी, श्रीमती अनीता, हर्ष, शिवांगी, डॉक्टर पिंसी जैन, आगरा परिवार शाहबाज परिवार के लिए भी मंगलमय शुभकामना प्रेषित करते हैं। ओम ह्रीं रम सुंदर शरीर विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं रम सुगंधित बप्पू विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं रम श्वेत रहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं रम मलमूत्र रहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं रम हितमित वचन सहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं रम अतुलबल विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं रम श्वेत रक्त विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम अष्टाधिक सहज लक्षण विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम सम चतुर्थ संस्थान विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम वज्र वृषभ नारद सहनन विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम सुविक्षिता विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम आकाश गमन विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम चतुर्मुख विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम दया दृष्टि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम उपसर्ग रहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम कबलाहार रहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम संपूर्ण कला विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम नक्केश वृद्धि रहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम अपलक दृष्टि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम छाया रहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम सर्वभाषा विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम मैत्री भाव विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम दिशा निर्मलता विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम निर्मल आकाश विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम सर्व ऋतु फलित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम निर्मल भूमि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम स्वर्ण कमल विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम सुगंधित पवन विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम जय ध्वनि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम गंधोदक वृष्टि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम कंटक भूरहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। ओम ह्रीं रम पंच आश्चर्य विशेषण युक्त श्री मुनीश्वरनाथ मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम धर्म चक्र विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम अष्टमंगल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम अशोक वृक्ष विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम सिंहासन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम चतुष्षष्टि चामर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दुंदुभि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं छत्रत्रय विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम पुष्प वृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम भामंडल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दिव्य ध्वनि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अनंत ज्ञान विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अनंत दर्शन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम अनंत बल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अवधि ज्ञान बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम मनः परे ज्ञान बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम केवल ज्ञान बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम बीज बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम कोष्ठ बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम पदानुसारणी बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। तत्व बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दूर स्वादित्य बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दूर घ्राणत्व बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दूर दर्शित बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दूर श्रवणत्व बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दस पूर्वित बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम चतुर्दश पूर्वित बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम अष्टांग महानिमित्त बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम प्रज्ञा श्रवणत्व बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम प्रत्येक बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम बाधित बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अणिमा विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं महिमा विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम लघिमा विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं गरिमा विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम प्राप्ति विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम पराक्रम विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम ईशत्व विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम वाशित्व विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अप्रतिघात विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अंतर्ध्यान विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम कामरूप विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम नवस्थलगामी चारण क्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम जल चारण क्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम जंघा चारण क्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम फल पुष्पत्र चारण रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अग्निधूम चारण क्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम मेघधारा चारण क्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम तंतु चारण क्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम ज्योतिष चारण क्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम मरुच्चारण क्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम उग्र तप रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दीप्त तप रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम तप्त तप रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम महातप रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम घोर तप रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम घोर पराक्रम तप रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम घोर ब्रह्मचर्य तप रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम मन वचन काय त्रियुग बल रिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम आमूर्ष और सिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम छैलौष सिद्धि युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम जल्ला शशिद्युक् श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम मल्ला शशिद्युक् श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम सर्वा शशिद्युक् श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम विप्रस आशशिद्युक् श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम मुख निर्विसृद्युक् श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम दृष्टि निर्विसृद्युक् श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। 8 कलश से इस बड़ी श्रद्धा से 8 कलश करें, 100 कलश पूरे हुए। ओम ह्रीं रम आसी विसृद्धियुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम दृष्टि विसृद्धियुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम क्षीर स्राविश्रिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम मधुस्राविरश्रिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम अमृतस्राविरश्रिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम सर्पी स्राविश्रिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम क्षीण मानस रिद्धियुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम क्षीण महालय रिद्धियुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। मुनिश्वतनाथ भगवान की जय। मुकुट वाले आ जाओ। श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमर्ते भगवते श्रीमते। ओम ह्रीं क्रों मं पापं खंडय खंडय जय जय दय दय पच पच पाचे पचे। ओम नमो अर्हं झं झीं छीं हं शा झं वं ह्रा या शा छां छीं छूं छे छै छौं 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 छं छा छीं ह्रां ह्रीं ह्रूं ह्रे ह्रौं ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमो हृति भगवते श्रीमते ठाठास्माकं परम पूजाचार्य भगवंत श्री समय सागर जी महाराज आरोग्यार्थम भारतवर्ष जितने आचार्य मुनि आर्का छुल्लक चुल्ले संघ है समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्यसिद्धार्थम शरणार्थम श्रीमद् भगवत अरह सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान निहालचंद जी, श्रीमान राकेश मोहन जी, श्रीमती सुमन जी, चंद्रमोहन जी, श्रीमती संतोष जी, गणेश जी, श्रीमती ममता जी, लीलाकांत जी, श्रीमती प्रीति जी, मयंक जी, श्रीमती नेहा जी, प्रशांत जी, श्रीमती रुचिका जी, प्रतीक जी, श्रीमती रचना जी, वैभव जी, श्रीमती शिमी जी, प्रामंजुल जी, कुनिका जी, हितेश जी, हितेश को प्रथम देव दर्शन हेतु मंगलमय शुभकामना। पहाड़िया परिवार किशनगढ़ की बहुत बहुत मंगलमय शुभकामना। श्रावक श्रेष्ठ श्री पंचाराम जी, श्रीमती शकुंतला देवी जी, श्रीमान राजीव जी, श्रीमती प्रीति जी, सेजल जी, शंभव जी, ललित जी, मनीष जी, संजीव जी जैन, समस्त जैन प्रॉपर्टी परिवार सकरपुरा दिल्ली के लिए मंगलमय परिवार सुख शांति समृद्धि आरोग्यता की मंगलमय शुभकामना। श्रावक श्रेष्ठ रविंद्र जी, अनीता जी, हर्ष जी, शिवांगी जी, डॉक्टर पिंसी जी, आगरा एंड शाहबजाज परिवार आगरा के लिए बहुत बहुत मंगलमय शुभकामना। अजय जी सरावगी स्वातलावर्तम अहमदाबाद निवासन अजय जी सरावगी स्वातलाव की मंगलमय शुभकामना। श्रेष्ठ श्रीमती पुष्पा जी, ऋषभ जी, हिना जी, रिया जी, राशि जी जैन राजाखेड़ा परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ दिनेश जी, किरण जी, कुमारदीप जी, विशालदीप जी, नेहा जी, आस्था जी, ध्यानसी जी, ऋषित जी, मुंबई निवासना परिवार की शुभकामना। श्रेष्ठी बीरन जी, सुनीता जी, गर्भित जी, पलक जी, मिरारा जी, मितांश जी, धारणावत परिवार उदयपुर के लिए शुभकामना। श्रेष्ठी राजीव जी, अनुराधा जी, हरप्रीत जी, सौमिल जी, यसी जी, गढ़ा कोटा सागर के लिए मंगलमय शुभकामना। श्रेष्ठी सुरेश चंद जी, श्रीमती देवी जी, अभिषेक जी, सैंकी जी, राजाखेड़ा परिवार के शुभकामना। श्रेष्ठी विनोद जी, माया देवी जी, हेमचंद जी, बंस जी, मुरैना परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ रूपेश कुमार जी, आरती जी, यस जी, अमन जी, मकराना निवासना समस्त परिवार के लिए शुभकामना। श्रेष्ठी प्रदीप कुमार जी, मीरा जी, सोनू जी, रुचि जी, श्रेयान जी, एंजल जी, आगरा निवासना पूरे परिवार के लिए बहुत बहुत। अशोक कुमार जी, अंजना जी, आशीष जी, तोसी जी, अक्षय जी, आशीष जी, मोली जी, दिया जी, इंदौर परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ जीवन रमेश चंद जी, राजकुमार जी, आकर्ष जी, वांगलिक हेतु मंगलमय शुभकामना। निकिता जी, अतुल जी, पुण्यान जी, अंकिता जी, नीरज जी, आद्या जी, बहना भरतपुर निवासा परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ जीवन दर्शनमाला जी, यशवीर सिंह जी, श्रीमती सीमा जी, प्रशांत जी, श्रीमती छवि जी, षष्ठी के मांगलिक हेतु मंगलमय शुभकामना। दिल्ली निवासना श्रेष्ठ जीवन यश विजय जी, गौरव जी, सौरभ जी, कविता जी, चारू जी, मेरा जी, दिल्ली परिवार शुभकामना। श्रेष्ठ अरविंद जी, बबीता जी, स्वास्थ्य लाभार्थम अंकुर जी, IRS समर विघ्न बाधा निवारणार्थम समस्त नमस्कार। सफलता की मंग अंकुर जी की शुभकामना। अंकुश जैन आरोग्यार्थम दिल्ली निवासना श्रेष्ठ शीलचंद जी, श्रीमती स्नेहता जी, राहुल जी, श्रीमती मिनी जी, दिव्या जी, कोपल जी, नवीन जी, दीपक जी, रजनी जी, आद्या जी, अदिति जी, भोपाल आसनसोल परिवार शुभकामना। डॉक्टर अमित जी, डॉक्टर कविता जी, ओजल जी, ओसिन जी, निष्प्रय जी, दमोह निवासना पूरे परिवार के लिए शुभकामना। अतुल जैन प्रीति जैन विवाह वर्षगांठ की शुभकामना। सुरेश चंद जी, प्रफुल्ल जी, निर्मल जी, समस्तपुर डिग्गीमाला ब्यावर निवासना। यश जैन, रूपेश जैन, रजनी कशिश जैन, समस्तपुर डबरा Gwalior Dulichand Jain lungs cancer operation स्वास्थ्य लाभार्थम प्रिय मंगल में शुभकामना। श्री शांति भट्टारक पाद प्रसाद सद्धर्म श्री वलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म सस्य परसवर्गा प्रसन्तुना। ओम ऋषभद श्री वर्धमान पर्यंत चतुर्विंशति अरंतो भगवंत सर्वज्ञ परमंगल नाम दिया समस्त शांतियारा परिवार मित्र च सिद्धिं तन्वन्तु सद्धर्म कार्य मित्र च सिद्धिं प्रच्छन्तुना। ओम नमरते भगवते श्रीमते श्रीमत् पासितंगराय श्रीमद् रत्नतुरुपाय दिव्य तेजमूर्ताय प्रभा मंडल मंडिताय द्वादश गण शतानंद चतुष्ट सहिताय समोसरण केवल ज्ञान लक्ष्य शोभिताय अष्टादश षड्चत्वारि गुण सहिताय परमेष्टि परम प्रेताय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोक मही व्याप्ताय अनंत संसार चक्र परिवर्तनाय अनंत ज्ञान दर्शन सुखताय त्रिलोक वसंकराय सत्य ज्ञानाय ब्रह्मणत भरत फणा मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोपसर्ग विनाशनाय घाती कर्म शंकराय अजरास्माकं श्रावक श्रेष्ठ श्रीमान निहालचंद जी, श्रीमान राकेश मोहन जी, श्रीमती सुमन जी, चंद्र मोहन जी, श्रीमती संतोष जी, गणेश जी, श्रीमती ममता जी, लीलाकांत जी, श्रीमती प्रीति जी, मयंक जी, श्रीमती नेहा जी, प्रशांत जी, श्रीमती रुचिका जी, प्रतीक जी, श्रीमती रचना जी, वैभव जी, श्रीमती शमी जी, प्रांजुल जी, कुनिका जी, हितेश प्रथम देव दर्शन मंगलमय शुभकामना। पहाड़ी परिवार किशनगढ़ बहुत बहुत शुभकामना। श्रेष्ठ पंचाराम जी, शकुंतला देव जी, राजीव जी, प्रीति जी, सेजल जी, संभव जी, ललित जी, मनीष जी, संजीव जी, समस्त जैन प्रवृत्ति परिवार सकरपुरा दिल्ली शुभकामना। श्रेष्ठ रविन जी, अनिता जी, हरजी, शिवांगी जी, डॉक्टर पिंसी जी, आगरा साहबाजाज परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ अजय जी सरावगी अहमदाबाद आरोग्यार्थम शीघ्र समस्त प्रकार की विघ्न बाधा और श्रीमती पुष्पा जी, ऋषभ जी, हिना जी, रिया जी, राशि यशी जी, राजाखेड़ा परिवार शुभकामना। दिनेश जी, किरण जी, कुमार दीप जी, विशाल दीप जी, नेहा जी, आस्था जी, ध्यानसी जी, ऋषि जी, ऋषित जी, मुंबई परिवार के लिए शुभकामना। श्री बीरेन जी, सुनीता जी, गर्भी जी, पलक जी, वीरांश जी, मितांश जी, समस्त धारणावत परिवार उदयपुर के लिए शुभकामना। राजीव जी, अनुराधा जी, अर्पित जी, सौमिल जी, असी जी, गढ़ाकोटा के लिए मंगलमय शुभकामना। श्रेष्ठ सुरेश चंद जी, श्रीमती देवी जी, अभिषेक जी, सैंकी जी, राजाखेड़ा परिवार शुभकामना। विनोद जी, मायादेवी जी, हेमचंद जी, बंस जी, मुरैना परिवार के मंगलमय शुभकामना। श्रेष्ठ रूपेश कुमार जी, आरती जी, यश जी, अमन जैन, मकराना परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ प्रदीप कुमार जी, मीरा जी, सोनू जी, रुचि जी, श्रान जी, अंजल जी, आगरा परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ अशोक कुमार जी, अंजना जी, आशीष जी, तोसी जी, अक्षय जी, आशीष जी, मौली जी, दिया जी, इंदौर परिवार के लिए मंगलमय शुभकामना। रमेश चंद जी, राजकुमार जी, आकर्ष जी को मांगलिक कार्य हेतु मंगलमय शुभकामना। निकिता जी, अतुल जी, पुण्यान अंकित जी, नीरजा जी, आद्या जी, बहना, भरतपुर जयपुर निवासना पूरे परिवार के लिए बहुत बहुत मंगलमय। श्रेष्ठ सीमा दर्शनमाला जी, यशवीर सिंह जी, श्रीमती सीमा जी, प्रशांत जी, श्रीमती छवि जी, षष्ठी के मांगलिक कार्य हेतु संबंधित मंगलमय शुभकामना। दिल्ली निवासना श्रेष्ठ यश विजय जी, गौरव जी, सौरभ जी, कविता जी, चारवी जी, मेरा जी, दिल्ली परिवार के लिए बहुत बहुत मंगलमय शुभकामना। डॉक्टर अमित जी, डॉक्टर कविता जी, ओजल जी, ओसिन जी, निष्प्रज दमोह परिवार शुभकामना। श्रेष्ठ शीलचंद जी, श्रीमती स्नेहलता जी, राहुल जी, श्रीमती मिनी जी, दिव्या जी, कोपल जी, नवीन जी, दीपक जी, रजनी, आद्या जी, अदिति जी, भोपाल आसनसोल परिवार की शुभकामना। अरविंद जी, बबीता जी, स्वास्थ्य लाभार्थ अंकुर जी, IRS सर्व विघ्न निवारण अंकुर जी IRS के लिए बहुत बहुत शुभकामना। अंकुश जी, दिल्ली आरोग्यता समस्त प्रकार की विघ्न समस्त जयंती परिवार अलवल के लिए भी बहुत बहुत मंगलमय शुभकामना। अतुल जी, प्रीति जी की विवाह शुभकामना। लक्ष्मण सुरेश चंद जी, प्रफुल्ल जी, निर्मला समस्त परिवार व्यवहार निवासना यश विजय जी, रूपेश जी, रजनी जी, कशिश जी, डबरा निवासना परिवार शुभकामना। उपस्थित समस्त समस्त दिगंबर जैन समाज भारत जिनके जन्मदिन उनकी शुभकामना, जिनका विवाह शुभकामना। किसी परिवार को रोगी दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य की मंगलमय शुभकामना। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शांति समस्त परिवार के लिए मंगलमय शुभकामना। व्याधिम घिनंतो व्याधिम घिनंतो व्याधिम घिनंतो। श्री जिन विशुपद अस्माकं सेवकानां सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षीणा से दुष्कर्मशाय दिव्य तेजमूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्व विघ्न प्रनाशनाय स्वरूपपत्ति विनाशनाय सर्पर्क क्षुद्रभद्र विनाशनाय सर्वरिष्ट शांतिकराय। ओम राम ह्रीं रूम रघुरास्य नमः। मम सर्व विघ्न शांतिं कुरु कुरु मम तुष्टिं कुरु कुरु मम सपुष्टिं कुरु कुरु स्वाहा। मम कामं रति कामं बलि कामं क्रोधं पापं वैरं च अग्निवायुभयं सर्व शत्रु विघ्नं सर्वोपसर्गं सर्व विघ्नं सर्व राजभयं सर्व चोर दुष्टभयं सर्व सिंहादिभयं सर्व ग्रहभयं सर्व दोष व्याधिं डामरं च सर्व परमंत्रं सर्व आत्मघातं परघातं च सर्व शूल रोगं कुक्षि रोगं अक्षि रोगं शिरो रोगं जर रोगं हृदय रोगं मधु रोगं कर्ण रोगं फंगस रोगं कैंसर रोगं लंपि समस्त रोगं च सर्व नरमारे सर्व गजस्सुगो महिष्मारे सर्वास्य धार्मिक पत्र पुष्प फलमारे सर्व राष्ट्रमारे सर्व क्रूर वैताल साकनी डाकनी भयानी सर्व वेदनियम सर्व मोहनियम सर्व वासमारे अस्माकं श्रावक श्रेष्ठ श्रीमान निहालचंद जी, श्रीमान राकेश मोहन जी, श्रीमती सुमन जी, चंद्रमन, श्रीमती संतोष जी, गणेश जी, श्रीमती ममता जी, लीलाकांत जी, श्रीमती प्रीति जी, मयंक जी, श्रीमती नेहा जी, प्रशांत जी, श्रीमती रुचिका जी, प्रतीक जी, श्रीमती रचना जी, वैभव जी, श्रीमती शम्मी जी, प्रांजुल जी, कुनिका जी, हितेश जी, प्रथम देव दर्शन के मंगलमय शुभकामना। समस्त पहाड़ी परिवार के संगठन के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ पंचाराम जी, शकुंतला जी, राजू जी, प्रीति जी, सेजल जी, सम्मा जी, ललित जी, मनीष जी, संजीव जी, समस्त जैन परिवार सकरपुरा दिल्ली के लिए बहुत बहुत मंगल। परिवार सुख शांति समृद्धि आरोग्यता की मंगलमय शुभकामना। श्रेष्ठ रविंद्र जी, अनीता जी, हरजी, शिवांगी जी, डॉक्टर पिंसी जी, आगरा साहब बजाज परिवार के लिए बहुत बहुत मंगलमय शुभ। अजय जी, सराव जी, स्वातलावर्त अहमदाबाद निवासना, श्रीमती पुष्पा जी, ऋषभ जी, हिना जी, रिया जी, रयशी जी, राजाखेड़ परिश्रम, दिनेश जी, किरण जी, कुमारदीप जी, विशालदीप जी, ध्यानसी जी, ऋषित जी, नेहा जी, आस्था जी, मुंबई परेश कुमार, बीरन जी, सुनीता जी, गर्भित जी, पलक जी, मिरान जी, समस्त परिवार के लिए मंगलमय शुभकामना। श्रेष्ठी राजीव जी, अनुराधा जी, अर्पित जी, सोमिल जी, असी जी, गलाकोटा परिवार के लिए मंगलमय शुभकामना। सुरेश चंद जी, श्रीमती देवी जी, बेबी जी, अभिषेक जी, सैंकी जी, राजाखेड़ा परिवार शुभकामना। विनोद जी, माया देवी जी, हेमचंद जी, वंशी मुरैना परिवार के लिए मंगल शुभकामना। श्री रूपेश कुमार जी, आरती जी, अजी, अमन जी, मकराना परिवार शुभकामना। प्रदीप कुमार जी, मीरा जी, सोनू जी, रुचि जी, सरान जी, अंजलि जी, आगरा परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ शिवान अशोक कुमार जी, अंजना जी, आशीष जी, तोसी, अक्षय जी, आशीष जी, मौली जी, दिया दिवा जी, समस्त परिवार के लिए मंगल शुभकामना। इंदौर परिवार रमेश चंद जी, राजकुमार जी, आकर जी के जन्मदिन की मंगल शुभकामना। मांगलिक कार्य हेतु आकर्ष के लिए बहुत बहुत शुभकामना। निकिता जी, अतुल जी, पुण्यान जी, अंकिता जी, नीरज जी, आद्या जी, बयाना भरतपुर जयपुर परिवार के लिए बहुत बहुत मंगलमय शुभकामना। फिर कहते हैं अशुभ करंजन दुखानी, अशुभ करंजन दुखानी, अशुभ करंजन दुखानी, दुष्ट कृतान मंत्र तंत्र दृष्टि मिष्टि छल छिद्र दोषान सर्व दुष्ट देव दाना भी नन्हा सिंह दोषान सरष्टकुली नागजनित विषयानि स्थावर जंगम वृश्चिक सर्पादि दोषान षष्ठ्याष्टपति दोषान परशत्तुमाटन विद्वेषन मोहन वशीकरण दोषान ओम ह्रीं असभ्य सर्व दिगंबरजन ज्ञानोदित छेदन लाले जन ज्ञानोदित छेदन समस्त कार्य सानंद संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौरभि शांति पूरा पूरा सर जीवानंदन सर जनानंदन सर भव्यानंदन सर गोकुलानंदन सर राजानंदन सर ग्राम नगर खेट करवट मट्टा पत्तल संभानंदनम सर्वानंदनम कुरु कुरु स्वाहा। यस सुखम त्रिशुलोकेशु व्याधि वृषम वर्जितम अभ्यम क्षरोगं शस्त्रस्तु विधेयते। श्री शांतिरस्तु, शिवमस्तु, जयोस्तु, नित्यम आरोग्यमस्तु। समस्त शांतिधारा परिवार के लिए मंगलमय शुभकामना। तुष्टिरस्तु, पुष्टिरस्तु, समृद्धिरस्तु, कल्याणमस्तु, सुखमस्तु, अभिवृद्धिरस्तु, दीर्घायुरस्तु, कुल गोत्र धन्नानि सदा सन्तु, सद्धर्म श्री बलायु आरोग्यैश्वर्य विवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं अवसना विद्याण वृताणं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अवसना विद्याण वृताणं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं अवसना विद्याण वृताणं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं अवसना विद्याण वृताणं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं अवसना विद्याण वृताणं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं अवसना विद्याण वृताणं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं अवसना विद्याण वृताणं रम सब शांतिं कुरु कुरु स्वाहा। आयुर्वल्ली विलासं सकल सुखफलदल्पं धीरं वीरं समेत्कृतिं सिद्धिं वृद्धिं समृद्धि प्रदुच्चे प्रतापं कांतिं शांति समाधि वृतता जगमां मतमां शांतिधारा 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 संपूजकानां प्रतिपालकर्तीन्द्र समान तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र शांतिनाथ श्री मुनिश्वतनाथ भगवान की जय। आप यहाँ आ जाएं, आप वहां चले जाएं।